हरिः ओम्। पान्त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्गढ कुम्भोच्चाद्रिविपाटनादिकपटुप्रत्येकवज्रायुधाः श्रीमत्कण्ठीरवास्य प्रददसुनकरादारितारातिदूर प्रध्वस्तद्वान्तशान्तप्रविततमनसा भाविता भूरिभागैः लक्ष्मीकान्तः समन्ततोऽपि कलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोतिदाग्निस्फुरत् खद्योतोपमविस्फुलिङ्गपसिता ब्रह्मेश शक्रोत्कराः श्रीमद्विष्णुवङ्घ्रिनिष्ठातिगुणगुरुतम श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वल जल सत्पांसवो अस्मान् पुनन्तु वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितश्री तवलितगगुभा प्रेम भारं बभार उत्कण्ठा कुण्ठकोला हलजवविदिता जस्रसेवानुवृद्ध प्राज्ञात्मज्ञानधूतान् दतमसुमनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढ प्रकटन सकटात्कार संगृह्यमान प्रांत प्राग्र्याङ्घ्रिपीठोत्थित कनकरजः पिञ्जरा रञ्जिताशाः जन्मादिव्याधिपादि प्रतिहति विरह प्रापकानां गुणानाम् अग्र्यानाम् अर्पकानां चिरमुदित चिदानन्द सन्दोहदानाम् एतेषामेष दोष प्रमुषित मनसां द्वेषिणां दूषकानां दैत्यानाम् आर्तिमन्दे तमसि विदधतां संस्तवेन अस्मि शक्तः अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्रद्युमनिफनिवयो नायकाद्यैरिहाद्य मद्वाक्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारं पातारं पारमेष्ट्यं पदमपविपतः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचिर्निकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजेयो व्युदितदिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योदार्यां गदाग्र्याम् अयं ह्य सुमतिं वायुदेवो विदद्यात् अध्यात्मज्ञाननेता यदि वरमहितो भूमिपूषामनिर्मे संसारोतापनित्योपशमदसदय स्नेहः साम्बपूर प्रोद्यद्विद्यानुवद्यद्दितुमनिकरणश्रेणिसम्पूरिताशः श्रीवत्साङ्कादिवासोचिततर सरल श्रीमदानन्दतीर्थ क्षीराम्भोधिर्विविन्ध्यात् भवदनभिमतं भूरि मे भूतिहेतुः मूर्धन्येषोऽञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाशक्षेत्रे धात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्विभर्त्रे अत्यन्तं सन्ततं त्वं प्रदिश पदयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिमेकां भगवत उत ते माधवस्यातवायोः साभ्रोष्णाभिशुशुभ्रप्रभमभयनभो भूरि भो भृद्विभूति भ्राजिष्णुर्भोगुर्भूनां भवनमपि विभो अभेदि बप्रे बभूवे येन ब्रो विभ्रमस्ते भ्रमयत सुभृशं बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभासस्त्विति भयमभिभूर्भोक्ष्यतो मायभिक्षून् एमं भावं भजन्ते सुरमुखसुजनाराधितं ते तृतीयं भासन्ते भासुरैस्ते सहचरचरितैश्चामरैश्चारुवेशाः वैकुण्ठे घण्टलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचपरसुलभा श्लेषसम्मोदसान्द्राः आनन्दान् मन्दमन्दा ददति मरुतः कुन्दमन्दारनन्द्या वत्या मोदान्तदानां मृदुपदमुदितोद्गीतकैः सुन्दरीणां वृन्दैरावन्द्यमुक्तेन्द्वहि मगुमदनाहीन्द्रदेवेन्द्रसेव्ये मौकुन्दे मन्दिरेऽस्मिन् अविरतमुदिनां मोदिनां देवदेव उत्तप्तात्युत्कटत्विट्प्रकटकटकटध्वानसङ्घट्टनोद्यत् विद्युद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्ख्वादिते बाधितां गान् उद्गाढं पात्यमानात् तमसि ततैतः किङ्करैः पङ्किरेते पङ्क्तिर्ग्राम्णां गरिम्ना ग्लपयति हि भवद्वेषिनो विश्वदाद्य अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यानसन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिकस्वर्गिसेव्यां प्रपन्नः यस्तुदास्ते स आस्ते अधिभवमसुलभक्लेशनिर्मोकमस्तप्रायानन्दं कथं छिन्नवसति सततं पञ्चकष्टे अतिकष्टे
क्षुत्क्षामान् रूक्षरक्षो रथकर्णकरक्षुण्ण विक्षोभिताक्षान् आमग्नान् अन्धकूपे क्षुरमुखमुग्रैः पक्षिभिर्विक्षताङ्गान् भूयासृङ्मूत्रविष्टा कृमिकुलकलिले तत्क्षणाक्षिप्तशक्त्यात् जास्त्रव्रातादितांस्त्वद्विष उपजिहते वज्रकल्पा जलूकाः मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरैतर्जन्म मृत्यामयानां गोविन्दे देहि भक्तिं भवति च भगवन् ऊर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणबृहतीं शाश्वतीम् आशुदेव विष्णोरत्युत्तमत्वात् अखिलगुणगणैस्तत्र भक्तिं गरिष्ठाम् आश्लिष्टे श्रीधराभ्याम् अमुवत परिवारात्मना सेवकेषु यः सन्दत्ते विरिञ्चि श्वशनवेगपानन्तरुद्रेन्द्रपूर्वे स्वाध्यायं स्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञानमुक्तिभाजः सुखयसि हि गुरो योग्यता तारतम्यात् आदत्से मिश्रबुद्धिं स्त्रिदिव निरयभूगोचरा नित्यबद्धान् तामिश्रां दादिखाके तमसि सुबहुलं दुःखयस्यन्यथाज्ञान् विष्णोराज्ञाभिरुक्तं श्रुतिशतम् इतिहासादि चाकर्णयामः तेहं वरं हनुमानिति महितमहापौरुषो बाहुशाली ख्यातस्ते ग्रयोऽवतारः सह्य बहुब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वान् अघरहरयितं निर्दहन् देहवाजाम् अम्हो मोहापहो यः स्पृहति महतीं भक्तिमग्न्यापि रामे प्राक्पञ्चाशत्सहस्रैः व्यवहितममितं योजनैः पर्वतं त्वं यावत् सञ्जीवनाद्यौषधनिधिमधिकप्राणलङ्कामनैषैः अद्राक्षे धृत्पतन्तं तत उदिगिरिमुत्पाटयन्तं गृहीत्वा यान्तं के राघवाङ्ग्रौ प्रणतमपि तदैकक्षणे त्वां हि लोकः क्षिप्तः पश्चात् शरीलं शतमतुलमते योजनानां च उच्चस्तावत् विस्तारवांश्च प्युपललवैव व्यग्रबुद्ध्या त्वयातः स्वस्वस्थानस्थितातिस्थिरशकलशिलाजालसंश्लेषनष्टच्छेदाङ्क प्रागिवाभूत् कपिवरवपुषस्ते नमः कौशलाय दृष्ट्वा दुष्टादिपोरस्फुटितकनकसद्वर्म दृष्टास्ति कूटं निष्पिष्टं हाटकाद्रि प्रकटतटतडाकादिशङ्को जनोऽभूत् येनाजौ रावणारी प्रियनटनपटो मुष्टिरिष्टं प्रदेष्टं किं नेष्टे मे सतेष्टा पदकटकतडित्कोटिभामृष्टकाष्ठः देव्या देश प्रणीति द्रुहिण हरवरावद्य रक्षो विधाता द्यासेवोदयाद्रः सह भुजमकरोद्रामनामा मुकुन्दः दुष्प्रापे पारमेष्टे करतलमतुलमूर्ध्नि विन्यस्य धन्यं तन्वन् भूय प्रभूत प्रणय विकसिताब्जेक्षणस्त्वेक्षमाणः जग्ने निघ्नेन विघ्नो बहुलबलभगध्वंसनाद्येन शोचत् विद्विप्रानुक्रोशपाशैरसुविद्युति सुखस्य गचक्र जनानाम् तस्मै ते देव कुरुमः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मतीनां प्रथममतचयो नर्मणा निर्ममात निर्मृत्नत्ययत्नं विजरवरजरासन्दकायास्ति सन्धीन् युद्धे त्वं सत्वरे वा पशुमिव दमयन् विष्णुपक्षद्विडीशम् यावत् प्रत्यक्षभूतं निखिलमगभुजं तर्पयामासितासौ तावत्या योजितृप्त्या किमु वद भगवन् राज्यसूयाश्वमेधे क्ष्वेलाक्षिनाटहासं तव रणमर्हन् उद्गतो दामबाहो बहुवक्षौ हिन्यनीकक्षपणसुनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं च कर्त स्वयमयमतसं वक्तुमानन्दतीर्थ श्रीमन्नामन् समर्थः त्वमपि हि भूयोः पादपद्मं प्रपद्ये द्रुह्यन्तीं हृद्रुहं मां धृतमनिलबलाद्रावयन्तीम् अविद्या निद्रां विद्राव्य सद्यो रचनपटुमतापाद्य विद्या समुद्र वाग्देवी सा सुविद्या द्रविनदविदिता द्रौपदी रुद्रपत्न्यात् उद्रिक्ता द्रागभद्रा द्रहयितुदयिता पूर्वभीमाज्ञयाते याभ्यां शुश्रूषुरासीः कुरुकुलजनने क्षत्रविप्रोभिताभ्यां ब्रह्मभ्यां ब्रह्मिताभ्यां चितसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषात् द्विवचनविषयाभ्याम् उमाभ्याम् अमुभ्यां तुभ्यं च क्षेमदेभ्यः सरसिजविसल्लोचनेभ्यो नमोऽस्तु
गच्छन्सो गन्धिकातं पतिसहनुमतः पुच्छमच्चस्य भीम क्रोध्यर्तुं नाशकत्स त्वमुरुवपुषा भीषयामास चेति पूर्णज्ञानोजसोस्ते गुरुतमवपुषो श्रीमदानन्दतीर्थ क्रीडामात्रं तदेतत् प्रमददसुधियां मोहकद्वेषभाजां बह्वीकोटिरटीकः कुटिलकटुमतीन् उत्कटाटोपकोपान् द्राक्षत्वं शत्वरत्वात् चरणदगदया पोतयामासितारीन् उन्मत्या तत्यमित्या त्ववचनवचनान् उत्पतस्तथान्यान् प्रायच्च स्वप्रियायै प्रियतमकुसुमं प्राण तस्मै नमस्ते। देहादुत्क्रामितानाम् अधिपतरसतां वक्रमाद्वक्रबुद्धि क्रुद्धक्रोधैकवश्यः कृमिरिव मणिमान् दुष्कृते निष्क्रियार्थं चक्रे भूचक्रमेत्य क्रकचमिव सतां चेतसः कष्टशास्त्रं दुष्तर्कं चक्रपाणेः गुणगणविरहं जीवतां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपय पुनरैरादृतोऽन्यैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विदतमिदमिति ह्वेषपाषाण्डवादः तद्युक्त्या भासजालप्रसर विषतरुदाहदक्षप्रमाण ज्वालामालातरोऽग्निः पवन विजयते तेवता तृतीयः आक्रोशन्तो निराशा भयभरविवशश्वाशयाः चिन्नदर्पा वाशन्तो देशनाशस्त्वितिबतकुदीयां नाशमाशा दशाशु धावन्तो श्लीलशीला विततशपथशापा शिवाः शान्तशौर्याः त्वद्वाक्य सिंहनादे शपथि ददृशरे मायुगो मायवस्ते त्रिष्वप्येवावतारेश्वरिभिरपगृणं हिंसितो निर्विकार सर्वज्ञ सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः स्वच्छ स्वच्छन्दमृत्युः सुखयसि सुजनं देवकीं चित्रमत्र त्राता यस्य त्रिधाम जगदुदवशकं किं कराः शङ्कराद्याः उद्यन्मन्दस्मितश्री मृदुमधुमधुरालापपीयूषधारा पूरासेकोपशान्ता सुखसुजनमनोलोचन पीयमानं सन्द्रक्षे सुन्दरं सन्दुहदिगमहदानन्दमानन्दतीर्थ श्रीमद्भक्तेन्द्रबिम्बं दुरितनुदुदितं नित्यदाहं कदानु प्राचीनाचीनपुण्योचयच्चतुरतराचारचच्चारुचित्ताम् अत्युच्चां रोचयन्तीं श्रुतिचितवचनां श्रावकांश्चोद्यचञ्चून् व्याख्यामुत्कातदुःखां चिरमुचितमहाचार्यचिन्तारतांस्ते चित्रां सच्चास्त्रकर्तश्चरणपरिचरान् श्रावयास्मांश्च किञ्चित् पीठे रत्नोपकलृप्ते रुचिररुचिमणिज्योतिषा सन्निसन्नं ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्या हि विद्याः सेवन्ते मूर्तिमत्यः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंसत्त्वपि तव भगवन्नर्तितद्यो वधूषु सानुक्रोशैरजस्रं जनिमृतिनिर्याद्यूर्मिमालाविलेऽस्मिन् संसाराब्दो निमग्नान् शरणमशरणान् इच्छतो वीक्ष जन्तून् युष्माभिप्रातितः सन् जलनिधिशयनः सत्यवत्यां महर्षे व्यक्तिश्चिन्मात्रमूर्तिः न खलु भगवतः प्राकृतो जातदेहः अस्तव्यस्तं समस्तश्रुतिगतमदमयैरत्नपूगं यथान्दै अर्थं लोकोपकलृप्त्यै गुणगणनिलयः सूत्रयामास कृत्स्नं योऽसौ व्यासाभिधानस्तमहमहर भक्तितत्त्वत्प्रसादात् सद्यो विद्योपलब्ध्यै गुरुतमगुरुं देवदेवं नमामि आज्ञामन्यैरधार्यां शिरसि परिशरत् रश्मिकोटिरकोटौ कृष्णस्याक्लिष्टकर्मा ददतनुसरणाद्दर्तितो देवसन्दैः भूमावागत्य भूमन् असुकरमुकरो ब्रह्मसूत्रस्य भाष्यं दुर्भाष्यं व्यस्य तस्योर्मणिमत उदितं वेद सद्युक्तिभिस्त्वम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रूप्यपीठापिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेहे पारिव्राजादिराजः पुनरपि बदरीं प्राप्य कृष्णं जनत्वा कृत्वा भाषानि सम्यक् व्यतनुज भवान् भारतातप्रकाशम् वन्दे त्वं त्वासुपूर्णप्रमतिमनुदिना सेवितं देववृन्दै वन्दे वन्दारुमीशे श्रियौतनियतं श्रीमदानन्दतीर्थं वन्दे मन्दाकिनीसत् सरिदमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान् मोदयन्तम्
सुब्रह्मण्याख्यसूरेः सुत इति सुवृषं केशवानन्दतीर्थ श्रीमत्पादाब्जभक्तः स्तुतिमकृतहरे वायुदेवस्य चास्य तत्पादाचादरेण ग्रथितपदलसन्मालया त्वेतया ये सम्भ्राद्यामो नमन्ति प्रदतमतिगुणा मुक्तिमेते व्रजन्ति। ॐ पान्त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्गठा कुम्भोच्चाद्रिविपाटनादिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनकरादारितारातिदूर प्रध्वस्तद्वान्तशान्त प्रविततमनसा भाविता भूरिभागैः लक्ष्मीकान्तः समन्ततो विकलयन्नैवेश दुस्ते समं पश्याम्युत्तमवस्तुदूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षिणेत्रकुटिलप्रान्तोतिदाग्निस्फुरत् खद्योतोपमविस्फुलिङ्गपसिता ब्रह्मेश शक्रोत्कराः। हरिः ओम्।